शिवोऽहं रुद्रनामं भजेऽहम् वीरभद्राय अग्निनेत्राय घोरसंहारः सकललोकाय सर्वभूताय सत्यसाक्षात्कारः शम्भो शम्भो शङ्कर ॐ शिवोऽहं रुद्रनामं भजेऽहं भजेऽहं हर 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 महादेव ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शृङ्गाय च वसुमताय च नमः रुद्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्ते हरीयते च नमो वृक्षे या हरिके च नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रिनेत्रशूलगात्रम् सत्यप्रभाव दिव्यप्रकाश मन्त्रस्वरूपमात्रम् निष्प्रपञ्चादि निष्कलङ्कोऽहं निजपूर्ण